ओम श्री गुरुभ्यो नमः श्री गणेशाय नमः हरि ओम नमस्ते रुद्रमन्यवतु दैशवे नमः बाहुभ्यं तते नमः जाते रुद्रशिवा तनुरघोरापकाशिनी त्वयानुस्तुतसन्तमया गिरीशन्तभिचाकशिजामिषुं गिरीशन्तहस्ते विभर्ष्यस्तवे शिवाङ्गिरित्रतां गुरुमाहिंसि पुरुषं जगतशिवी नमचषत्वा गिरीशाच्छवदामसि जथा न सर्वमि जगदक्ष्मसुमना सतद्यवोचतधीभक्तप्रथमोदयभीषक अहीगं च सर्वानुजम्बयन सर्वासु जातु धन्यधराचिः परासु वसौ यस्ताम्रोरुणौ तव बृहजमङ्गलः जे चैनकुमरुद्रावीतु दिख्युश्रिताः सहस्रश वैखागं हेळयीमहे असूयवधर्पति नीलग्रीवो विलोहितौ तेनं गोपादृशन्नदृशन्दहार्ष सदृष्टमुडयातिनः नमोस्तुल्यग्रीवाय सहस्राख्याय मिडुषे अतो जस्य सत्त्वानुभवन्तेभ्यो करं नमः प्रमुञ्च धनुनस्तमभयोरज्ञोर्जां जाश्चते हस्तैषवः पराता भगवो वप बीज्यं धनुः कपर्दिनो विशल्यो बाणवाङ्मुतनिसन्नस्य जायशवापुरस्य निसङ्गतिः परीते धनुनो हेतिरस्मान् पुनक्तु विश्वतः ध्वजैषुधिस्तवारस्मन्निधेहितं जाते हेतिमिरोष्टमहस्ते बभूवते धनुः तयास्मन् विश्वतस्तमक्मया परिभुजवतत्य धनुष्ट्वगुं सहस्राख्यस्ते निजिर्जलनाम्नोकाशिवो न समनाभव नमस्तायुधाय नाथताय धृष्णवे उभाभ्यमुदते नमो बाहुभ्यां तव तन्नमानो महान्तमुदमानोर्वकं मानोक्यन्दमुदमानोक्किदं मानोपधिवितरं मोदमातरं मानः प्रियास्तन्नुरुद्रारीरिषाः मानस्त्वकितनयमानो आयुषि मानो कुमानो अस्पे सूरीरिषाः मानो विरारुद्रभामिनवद्यविष्मन्तः शतमित्वावामहे ओम स्वस्ति नो इंद्र वृद्धस्रवाः स्वस्ति न भूः विश्ववेदाः स्वस्ति नस्तारक्ष्यवरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम पयः पृथिव्यां पयो खदिषु पयो दिव्यन्तरिक्षे पयोधाः पयस्पतिः प्रतिशः सन्तु मह्यन्म ओम विष्णोरराटमसि विष्णुः स्मर्तेस्त्व विष्णुः शिवरसि विष्णु ध्रुवसि वैष्णवमसि विष्णवेत्वा ओम अग्निदेवता वातो देवता सूर्यो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवतादित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवता इंद्रो देवता वरुणो देवता ओम सद्योजातं प्रपद्यामि सद्योजाताय वै नमो नमः भवे भविनाति भवे भवस्वमां भवद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमो कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः घोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो सर्वसर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्यो तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवो मे अस्तु सदाशिवों द्यौः शान्त्यन्तरिक्षगुं शान्तिः पृथिवी शान्त्यापशान्त्युगधय शान्तिः वनस्पतय शान्ति विश्वेदेवाः शान्ति ब्रह्मं शान्ति सर्वगुं शान्ति शान्तिरेव शान्तिः सामा शान्तिरेधि ओम शान्तिः शान्ति शान्तिः सुशान्तिर्भवतु सर्वारिष्टशान्ति भवतु कालहर दुःखहर कंटकहर हर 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 महादेव पार्वतीपतये नमः।